नमो नमः। मम नाम मृणालिनी। मम नाम श्वेता। नमो नमः। मम नाम अंजलि लिमये। मम नाम श्रिया वेलपुरी। नमस्कारः। मम नाम अन्ना। अहं कजाकिस्तान देशे वसामि। मम नाम श्रीवाणी। नमो सर्वेभ्यः। मम नाम डॉक्टर राजलक्ष्मी। मम नाम निर्मला नागराजन अस्ति। नमो नमः। मम नाम जोनाली रॉय अस्ति। नमो नमः। मम नाम सफी। मम नाम निशा। अहं आयरलैंड देशस्य डब्लिन नगरे वसामि। नमो नमः। मम नाम इडा आयु विजयंती। अहम बाली द्वीपे इंडोनेशिया देशे वसामि। नमस्सर्वेभ्यः। मम नाम श्रीनिवासः। अहम स्कॉटलैंड देशे वसामि। संस्कृत वर्गस्य प्रथम दिवसात् आरभ्य मह्यम एकः प्रश्नः आसीत्। यदि अहम संस्कृत भाषायां संभाषणं कर्तुं शक्नोमि वा इति। सर्वेभ्यः मम वन्दनानि। नववर्ष शुभाशयः। मम नाम भगवती। मम नाम प्रमोदः। मम नाम स्मिता रमेशः। मम नाम गायत्री बाला। अहम् वमान देशे निवसामि। श्री गुरुभ्यो नमः। नमस्ते। मम नाम निरंजना अरविंद। नमस्ते। मम नाम अनितवशिनी। मम नाम अनंतश्री। आवाम मूलतया फ्रांस देशतः स्वः, परन्तु इदानीं आवाम भारते वसावः। मम नाम जेसिका रविनेश मुनिया। मम नाम कार्तिक राघवन। अहम स्विट्जरलैंड देशे जिरीवा नगरे वसामि। इदानीं संयुक्त राष्ट्र संघटने यूनाइटेड नेशंस ऑर्गेनाइजेशंस मध्ये कार्यं करोमि। संप्रति कोरोना संकट काले मम जीवने सुप्रधान घटना इति सुभाषित संस्कृतम कोर्स अभवत्। एतत् कार्यक्रमे भारतस्य श्रेष्ठतम पुरातन संस्कृत भाषा किञ्चिदेव अध्ययन कर्तुं शक्नोति इति मम वरिष्ठ उपलब्धि। संस्कृत भारत्याः कृते IIT रूर्की विश्वविद्यालयस्य कृते धन्यवादः। अहं केन्या देशे मुम्बासा नगर्यां वसामि। संस्कृत भारत्याः IIT रूर्क्याः कार्यकर्तृन् अहम् धन्यवादं ददामि। अहम् कनाडा देशे वसामि। सुभाषितं संस्कृतं कार्यम् उत्तमम् अस्ति। अहम् जर्मनी देशे निवसामि। संस्कृत भारती तथा IIT रूर्की उभयोः मिलित्वा उत्तमस्य कार्यस्य शुभारम्भम् अकरोत्। अद्य अहम् किञ्चित् संस्कृत सम्भाषणं कर्तुं शक्नोमि। अतीव आनन्दम् अनुभवामि। अहम् UAE देशे अबुधाबी नगरे वसामि। मह्यं संस्कृतं बहु रोचते। सुभाषितं संस्कृतं पाठ्यक्रमं द्वारा अहम् बहूनि विषयानि स्वल्पकाले एव पठितवती। अहम् रिच्मण्ड् नगरे साउत् आफ्रिका देशे वसामि। अहम् सुभाषितं संस्कृतं द्वारा संस्कृत भाषा पठामि। सुभाषितस्य माध्यमेन अनेकानि जीवनस्य उपयोगी मूल्यानि अपि पठितवती। अत्र सर्वकारकर्ता एवं गुरुणाम् अनेकानि शुभाशयः। धन्यवादः। जय हिन्द्। सुभाषितसंस्कृतगणस्य सर्वेऽपि स्वयंसेवकाः अत्यन्तप्रीतिपात्रया श्रद्धया वयं संस्कृतं शिक्षणं दत्तवान्। अतः सादर प्रणामः। अद्य अहं निस्संशयेन वदामि, संस्कृतभाषा नैवं क्लिष्टा न च कठिना। नमस्सर्वेभ्यः। जयतु संस्कृतं। जयतु भारतम्। अहम् इङ्ग्लेण्ड् देशे वसामि। अहं छात्रा। इतः पूर्वं संस्कृतभाषायाः प्राथमिकज्ञानं नास्ति। अहं सर्वान् शिक्षकान् धन्यवादानि समर्पयामि। एतत् अवसरं स्वीकृत्य अहं सर्वेषां कृते धन्यवादः वक्तुम् इच्छामि। मह्यं संस्कृतं बहु रोचते। सुभाषितं संस्कृतं कार्यक्रमः उत्तमः अस्ति। धन्यवादः। IIT रूर्क्याः स्वर्णवरप्रसादः सुभाषितं संस्कृतम् इति पाठक्रमः। प्रतिदिनं संस्कृतभारत्याः अध्यापकाः सम्यक् पाठयन्ति। सुभाषितानि व्याकरणम् अभ्याससूत्राणि प्रश्नमञ्चाः च उत्तमाः सन्ति। बहवः धन्यवादाः। अहम् आस्ट्रेलिया देशतः। अहम्
बहरीन देशे वसामि। सुभाषितं संस्कृतं कार्यक्रमः उत्तमः अस्ति। संस्कृत क्लब आईआईटी रूर्की मध्ये अहं मम हार्द्य धन्यवादः समर्पयामि। धन्यवादः। एषः अत्युत्तमः पाठन अनुभवः आसीत्। सर्वे अध्यापकाः विद्वांसः सन्ति। एषा सेवा सर्वलोकमङ्गला। सर्वेभ्यः संस्कृतपाठनार्थं शुभाशयः। अहं धन्योऽस्मि। बहु धन्यवादः। जयतु संस्कृतं, जयतु मनुकुलं। धन्यवादः। आदरणीय गुरुवर्य नंदकुमार महोदयः, विश्वजीत महोदयः, सुचित्रा महोदया, कार्यकर्ता गण, संयोजकः, सर्वेषां कृते हार्दः धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। सुभाषित संस्कृतं एक नूतन पाठ्यक्रम अस्ति। तद्वारा वयं सर्वेपि अन्तर्जालक माध्यमेन स्ववेगेन संस्कृत पठनं कर्तुं शक्नुमः। आईआईटी रूर्की संस्कृत भारती कर्मकारस्य दीक्षा दृष्ट्वा अहम् अतीव विस्मिता अस्मि। अहम् अमेरिका निवासी अस्मि। सुभाषित संस्कृतस्य सर्वे कार्यनिर्वाहकः अध्यापकः च मम बहवः धन्यवादः। संस्कृत माध्यमेन संस्कृतस्य पाठनम् इति महती उपयोगिनस्ति। पुनः हार्दं धन्यवादः। न्यूजीलैंड देशे वसामि। आईआईटी रुड़की एवं संस्कृत भारती द्वारा आयोजित सुभाषितम संस्कृतम कार्यक्रम उत्तम श्लाघनीयश्च अस्ति। अहम लाभान्वितोऽस्मि इति चिंतयामि। धन्यवाद। साधुवाद। अहम् गतविंशतिवर्षेभ्यः कुवैट् देशे वसामि। सुभाषित संस्कृत पाठ्यक्रमं मह्यं बहु रोचते। यद्यपि मम संस्कृतपठनं किञ्चित् विलम्बेन अभवत्, तदपि इति उत्तमकार्यक्रमतः अभवत्। अतः एष शुभारम्भम् इति चिन्तयामि। अग्रे सम्यक् पठितुं सिद्धा अस्मि। बहु सन्तोषी अस्मि। एतत् सर्वं संस्कृतभारती आईआईटी रुड़की संस्कृत क्लब् च मिलितप्रयासेव सम्भवम् अभवत्। सुभाषित संस्कृत इति पाठ्यक्रमे भागस्वीकरणीय अवकाशं मम अदृष्टम् अस्ति। धन्यवादः। अहम् सऊदी अरेबिया देशे रियाद नगरे वसामि। सुभाषितं संस्कृतं कार्यक्रमः उत्तमः अस्ति। धन्यवादः। अहम् आनन्दार्थं ज्ञानार्थं च संस्कृतं पठामि। अहम् आईआईटी रुर्की सुभाषितं संस्कृतं छात्रापि अस्मि। अहम् अपि संस्कृतं पठामि। अहम् संस्कृतं बहु इच्छामि। धन्यवादः। आईआईटी रुर्की संस्कृत भारत्याः एतत् कक्षायाम् अत्युत्तमं मम हृदयपूर्व धन्यवाद प्रणामं समर्पयामि। सर्व अध्यापकानां सर्व कार्यकर्तॄणां अहं नमस्कारं करोमि।